Bhagavad Gita chapter 6 text 16. नाति नाति अश्नतस् अश्नतस् नात्यश्नतस् नात्यश्नतस् तु तु योगो योगो नात्यश्नतस्तु योगो नात्यश्नतस्तु योगो अस्ति अस्ति योगोऽस्ति योगोऽस्ति नात्यश्नतस्तु योगोऽस्ति नात्यश्नतस्तु योगोऽस्ति नात्यश्नतस्तु योगोऽस्ति न चैकान्तं चैकान्तं न चैकान्तं न चैकान्तम् अनश्नतः अनश्नतः न चैकान्तम् अनश्नतः न चैकान्तम् अनश्नतः न चैकान्तम् अनश्नतः नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः न चाति चाति स्वप्न स्वप्न न चाति स्वप्न न चाति स्वप्न शीलस्य शीलस्य न चाति स्वप्नशीलस्य न चाति स्वप्नशीलस्य न चाति स्वप्नशीलस्य जागृतो जागृतो नैव नैव जागृतो नैव चार्जुन चार्जुन जागृतो नैव चार्जुन जागृतो नैव चार्जुनो जागृतो नैव चार्जुनो न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन नात्यश्नतस्तु योगोऽस्ति न चैकान्तं अनश्नतः न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन नात्यश्नतस्तु योगोऽस्ति न चैकान्तम् अनश्नतः न चाति स्वप्नशीलस्य जागृतो नैव चार्जुन। हरे कृष्ण।